एषः रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तोत्री रत्नावली शर्मा। सर्वकारेण इक्षु कृषकेभ्यः प्रदानार्थम् अवशिष्टानि 52 कोटिः रूप्यकाणि तत्कालं प्रदातुं निर्णीतम् वर्तते। प्रधानमन्त्रिणः पुष्पकमल दाहाल प्रचण्डस्य उपस्थितौ ह्यः उपविष्टेन सम्बद्ध मन्त्रालयानां मन्त्रिणां सचिवानां च उपवेशेन इक्षु कृषकाणाम् अवशिष्टं प्रदातव्यं वित्तं तत्कालं प्रदातुं निर्णीतमस्ति। उपवेशे प्रधानमन्त्री प्रचण्डः कृषि क्षेत्रं कृषकान् च प्राथमिकतायां संस्थाप्य उत्पादनोन्मुख नीतिं योजनां कार्यक्रमान् च निर्मातुं क्रियान्वयनाय तत्परतां च दर्शयितुं मन्त्रिणः सचिवान् च निरदिशदिति प्रधानमन्त्रिणः सचिवालयो ज्ञापयति। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः भाषते देशे भूमण्डलीकरणस्य बहुआयामिक प्रभाव वहन क्षेमा शिक्षा प्रणाली आवश्यकी वर्तते। महोत्तरी जनपदस्य गौरी डाँडा वर्तिनो जनता माध्यमिक विद्यालयस्य स्वर्ण जयन्ती समारोहे ह्यः प्रधानमन्त्री प्रचण्डः एकविंश्याः शताब्द्याः वैद्युताङ्कनयुते युगे नेपाल सदृशाः विकासशीलाः देशाः भूमण्डलीकरणस्य बहुआयामिक प्रभावे सन्तीति चर्चयन् अवदत् आधारभूतस्तरादेव पाठ्यक्रमेषु युगसापेक्षं गुणात्मक परिमार्जनम् आवश्यकं वर्तते। प्रधानमन्त्री प्रचण्डः संविधानस्य व्यवस्थां नवीनतम परिस्थितिं च दृष्टिगते विधाय शिक्षायां गुणात्मक रूपान्तरणं देशस्य महत्वपूर्ण कार्यभारोस्तीति हेतोः सर्वकारेण माध्यमिक शिक्षा विधेयकं संघीय संसदि प्रस्तुतमस्तीति प्रावोचत्। असौ अब्रवीत् सम्बद्ध निकायैः पक्षैश्च उत्थापितानां उचितानां न्यायपूर्णानां च याचनानां विषयाणां च सम्बोधन पुरस्सरं विधेयकं संसदा पारितीकृत्य शीघ्रातिशीघ्रं क्रियान्वयितुं सर्वकारः प्रतिबद्धो वर्तते। अपरस्मिन् प्रसंगे प्रधानमन्त्री प्रचण्डः एन्सेल संस्थायाः विषये अनुसन्धानाय सम्बद्ध निकायो निर्दिष्टोऽस्तीति हेतोः जनतायां भ्रमोद्भावन कार्यं न विधेयमिति उदयिरयत्। असौ सर्वकारेण राष्ट्रस्य अहिताय किमपि कार्यं कृतं नास्तीति समस्पष्टयत्। संचार सूचना प्रविधि मन्त्री रेखा शर्मा कथयति मन्त्रिपरिषदि परिवर्तनस्य कापि सम्भावना नास्ति। गत मार्गशीर्ष मासस्य 28 दिवसे उपविष्टस्य मन्त्रिपरिषदः उपवेशस्य निर्णयान् सार्वजनिकर्तुं ह्यः आयोजिते पत्रकार सम्मेलने मन्त्री शर्मा यथा बहि श्रूयते तथा मन्त्रिपरिषदः परिवर्तन सम्बद्ध विषये सत्तारूढानां दलानां मध्ये कोऽपि विमर्शो न विहित इति अवोचत्। मन्त्री शर्मा स्थानीयेन कृष्योत्पादनेन समुचितं मूल्यं विक्रय स्थानं च न लभ्यते परन्तु कानिचित् उत्पादनानि महार्घेण क्रेतव्यानि भवन्तीति अनयोः अवस्थयोः व्यावहारिकाय नीतिगताय च समाधानाय सर्वकारः सचेष्टो वर्तते इत्यभाषत। मन्त्री शर्मा वर्षावधौ सर्वकारः स्वलक्ष्यानुसारेणैव गतिशीलो वर्तते इत्यवोचत्। मन्त्री शर्मा अवोचत् सर्वकारस्य प्राथमिकता समृद्धिः सुशासनं सहजतया सेवा प्रवाहश्च वर्तते। मन्त्रिपरिषदः उपवेशेन विद्युत् उपभोग वृद्धि खनिजेन्धन न्यूनीकरण सम्बद्धां कार्ययोजनां नदी जलोत्पन्न विपद व्यवस्थापन राष्ट्रिय नीतिम् एतद् विक्रमवर्षीयाम् आयुध सामग्री 12 संशोधनयुतां नियमावलीं राष्ट्रिय बृहत् जलाधार व्यवस्थापन रणनीतिं च स्वीकर्तुं निर्णीतमिति च मन्त्री शर्मा अज्ञापयत्। बाजुरा जनपदस्य मार्तडी घटमुना मार्गस्य अन्तर्गते बडीमालिका नगरपालिकायाः द्वितीय वडा क्षेत्र वर्तिने खड़ीगाड स्थाने गत सायं ट्र्याक्टर यानं दुर्घटितं सत् 4 जनाः मृताः सन्ति। दुर्घटनायां बडीमालिका नगरपालिकायाः द्वितीय वडा क्षेत्रस्य 38 वर्षीयो देवराज जोशी 33 वर्षीया करिश्मा रोकाया तस्या एव नगरपालिकायाः प्रथम वडा क्षेत्रस्य 35 वर्षीयः चन्द्रदानी गौमूल ग्रामपालिकायाः षष्ठ वडा क्षेत्रस्य 63 वर्षीयः ट्र्याक्टर यान चालकः हिक्मत रोकाया च मृता इति बाजुरा जनपद प्रहरी कार्यालयस्य प्रहरी नायब उपरीक्षकः कविन्द्र सिंह बोहरा अज्ञापयत्। मार्तडी स्थानात् गौमूल ग्रामपालिकायाः घटमुना स्थानाय प्रस्थीयमानाभ्यां द्वाभ्यां ट्र्याक्टर यानाभ्यां परस्परं विहितस्य अतिक्रमणस्य क्रमे ट्र्याक्टर यानद्वयमेव दुर्घटितमिति नायब उपरीक्षकः बोहरा अवोचत्। उभयोरेव ट्र्याक्टर यानयोः प्रतियानं 4 जनेषु 4 जनाः कुशलिनः सन्ति इति प्रहरी सूचयति।
संघीय संसदः संसदीय श्रवण समित्या सर्वोच्च न्यायालयस्य प्रस्तावितयोः द्वयोः न्यायाधीशयोः ह्यः संसदीय श्रवणं विहितमस्ति। समित्या सर्वोच्च न्यायालयस्य प्रस्तावितः न्यायाधीशस्य महेश शर्मा पौडेलस्य टेकप्रसाद ढुंगाना इत्यस्य च श्रवणं विहितमस्ति। समित्यां सर्वोच्च न्यायालयस्य प्रस्तावितः न्यायाधीशः महेश शर्मा पौडेलः पूर्ववत् निश्चया कार्यं क्रियते इत्यवोचत्। प्रस्तावितः अपर न्यायाधीशः टेकप्रसाद ढुंगाना शीघ्रं न्याय सम्पादने न्यायालयेषु कार्यान्वयने नियमानानां योजनानां रणनीतीनां च अनुरूपेणैव आत्मना कार्यं विधास्यते इत्यवोचत्। संसदीय श्रवण समित्या प्रस्तावितानां न्यायाधीशानां अनुमोदनानन्तरं सर्वोच्च न्यायालयस्य न्यायाधीशानां नियुक्तिः भवति। निर्वाचनायोगेन आगामिनः माघ मासस्य 11 दिवसे सम्पत्स्यमाने राष्ट्रियसभा सदस्य निर्वाचने पञ्जीकारितानां 12 राजनीतिकदलेभ्यः निर्वाचनचिह्नानि प्रदत्तानि क्रमशः निर्धारितोऽस्ति। 79-200 वैक्रमाब्दस्य प्रतिनिधिसभा सदस्य निर्वाचने समानुपातिक निर्वाचन प्रणाल्यां प्राप्तस्य मतस्याधारेण क्रमनिर्धारणं विधाय निर्वाचनचिह्नानि प्रदत्तानि इति निर्वाचन आयोगस्य प्रवक्ता शालिग्राम शर्मा पौडेलः अज्ञापयत्। राजनीतिक दलेभ्यः निर्वाचन चिह्नानां प्रदानानन्तरं असैव पौष मासस्य 4 दिवसे स्वीकृतानां दलानां नामावली नेपाल राजपत्रे प्रकाशयिष्यते इति निर्वाचन आयोगेन ज्ञापितमस्ति। संचार सूचना प्रविधि मन्त्री रेखा शर्मा विकास समृद्ध्योः केन्द्रीकरणम् आवश्यकं सदपि देशः अधुनापि राजनीतिक विषयेषु एव अवरुद्धोऽस्ति इति टिप्पणीं करोति। गोरखापत्र संस्थानस्य प्रकाशनस्य दि राइजिंग नेपाल पत्रिकायाः 58तम वार्षिकोत्सवस्य अवसरे ह्यः काष्ठमण्डपे आयोजिते कार्यक्रमे मन्त्री शर्मा भावी कार्यसूचीं विकास समृद्ध्योः केन्द्रीकर्तुं बलं प्रादात्। असौ अकथयत् संचार माध्यमैरपि दायित्वपूर्वकं भूमिका बोढव्या। कार्यक्रमे संचार सूचना प्रविधि मन्त्रालयस्य सचिवः कृष्ण बहादुर राउत अगदत् गोरखापत्रेण क्षेम सार्वजनिक संस्थानस्य रूपेण अग्रे वर्धितव्यम्। भौतिक पूर्वाधार यातायात मन्त्री प्रकाश ज्वाला भाषते पश्चिम क्षेत्रस्य मूलमार्गस्य वज्रीकरण कार्ये भारतीय सीमक सुरक्षा बलस्य अवरोधस्य कारणेन विलम्बनं जायमानं वर्तते। राष्ट्रियसभायाः अन्तर्गतायाः प्रत्यायोजित व्यवस्थापन सर्वकारीय आश्वासन समितेः ह्यः सीमप्रासादे उपविष्टे उपवेशे मन्त्री ज्वाला कञ्चनपुर बेलौरी मार्गस्य वज्रीकरणस्य कार्ये भारतीय सुरक्षाकर्मिभिः अवरोधः सृष्ट इति असूचयत्। मन्त्री ज्वाला पत्राचारं विधाय कूटनीतिकं प्रयासं कर्तुं परराष्ट्र मन्त्रालयः अनुरुद्धोऽस्ति सूचयन् अवरोधस्य समाप्तेरनुपदमेव निर्माणकार्याय तीव्रता प्रदास्यते इति प्रावोचत्। उपवेशे समितेः सांसदः राष्ट्रिय गौरवस्य आयोजनानां निर्माणकार्यं शीघ्रं समापनीयम् इत्यत्र बलं प्रदाय सर्वकारेण अवरोधं समापयितुं प्रयासः विधातव्यः इति उदयिरयन्। ऊर्जो जलस्रोत सिंचन मन्त्री शक्ति बहादुर बस्नेत कथयति जलवायु परिवर्तनस्य प्रभावं न्यूनीकर्तुं विधीयमानाय प्रयासाय अतिरिक्तां गतिं प्रदातुं सर्वकारः प्रयत्नशीलो वर्तते। संघीय संसदः पूर्वाधार विकास समित्या ह्यः काष्ठमण्डपे आयोजिते कार्यक्रमे मन्त्री बस्नेत हरित गृह वायु रूपद्रव्यस्य उत्सर्जने नेपालस्य भूमिका न्यूना सत्यपि संकटः क्षतिश्च अधिकस्तः इत्यतः विश्व समुदायात् नेपालेन जलवायु न्यायः अपेक्षितोऽस्ति स्पष्टीकृतवान्। मन्त्री बस्नेत जलवायु परिवर्तनस्य कारणेन ऊर्जा क्षेत्रे विद्यमानायाः जटिलतायाः न्यूनीकरणेन सह विश्व समुदायात् प्राप्तव्यस्य सहयोगस्य कृते नेपालेन विशेष प्रयासः विधीयमानोऽस्ति इति असूचयत्। सभामुखः देवराज घिमिरे निगदति विश्वेस्मिन् विश्वे संस्कृतस्य महत्त्वं व्यापकतया वर्धमानमस्ति। सिन्धुपाल्चोक जनपदस्य इन्द्रावती ग्रामपालिकायाम् अवस्थितस्य सिपा 3 घरे संस्कृत माध्यमिक विद्यालयस्य 21-उत्तरैकशततमं वार्षिकोत्सवं ह्यः सम्बोधयन् सभामुख घिमिरे शिक्षा सर्वेषां कृते सुलभा विधेयेति अवोचत् इति समाचारः।